नीतिश्लोकालु अजरामरवत्प्राज्ञो विद्यामर्थं च साधयेत् गृहीत इव मृत्युना धर्ममाचरेत् अनभ्यासेन वेदानाम् आचारस्य च वर्जनात् न्न दोषाच्च मृत्युर्विप्राञ्जिघांसति अनभ्यासे विषं शास्त्रम् अजीर्णे भोजनं विषं विषं गोष्ठी दरिद्रस्य भोजनान्ते जलं विषम् अनेकसंशयोच्छेदि परोक्षार्थस्य दर्शनं सर्वस्य लोचनं शास्त्रं यस्य नास्ति अन्ध एव सः उदारस्य तृणं वित्तं शूरस्य मरणं तृणं विरक्तस्य तृणं भार्या निःस्पृहस्य तृणं जगत् एकेन शुष्कवृक्षेण दह्यमानेन वह्निना दह्यते हि वनं सर्वं कुपुत्रेणा कुलं यथा भूषणं चन्द्रः भूषणं पतिः पृथिव्या भूषणं राजा विद्या सर्वस्य भूषणम् त्यजदुज्जनसंसर्गं भज साधुसमागमं कुरु पुण्यमहोरात्रं स्मर दरिद्रता धीरतया विराजते कुरुपता शीलतया विराजते कुभोजनं चोष्णतया विराजते कुवस्त्रता शुभ्रतया विराजते परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जये तादृशं मित्रं विषकुम्भं पयोमुखम् पित्रोर्नित्यं प्रियं कुर्यादाचार्यस्य च सर्वदा तेष्वेव त्रिषु तुष्टेषु तपः सर्वं समाप्यते प्रविचार्योत्तरं देयं सहसा न वदेत् क्वचित् शत्रोरपि गुणा दोषा हत्या गुणगुरोरपि मातृवत् परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः माता समं नास्ति शरीरपोषणम् चिन्तासमं नास्ति शरीरशोषणं भार्यासमं नास्ति शरीरतोषणं विद्यासमं नास्ति शरीरभूषणं मित्रं स्वच्छतया रिपुं नवबलैर्लुब्धं धनैरीश्वरं कार्येण देजा मादरेण युवतीं प्रेम्णा समैर बान्धवान अत्युग्रं स्तुतिभिर् गुरुं प्रणतिभिर् मूर्खं कथाभिर् बुद्धं विद्याभिर् ऋषिकं रसेन सकलं शीलेन कुर्याद् ललितान्तानि गीतानि कुवाक्यान्तञ्च सौहृदं प्रणामान्तः सतां कोपो याचनान्तं हि गौरवम् लालयेत् पञ्चवर्षाणि दशवर्षाणि ताडयेत् प्राप्ते तु षोडशे वर्षे पुत्रं मित्रवदाचरे लोष्ठमर्दी तृणच्छेदी नखखादी च यो नरः सविनाशं व्रजत्याशु सूचकोषु चिरेव च